जय श्रीमन्नारायण। उत्तर अमेरिकायां अर्कन्सा नगरे बेंटनविल क्षेत्रे स्थित श्री रामानुजदास श्रीमन् वेणुगोपाल महोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। नवमोऽध्यायः राजविद्या राजगुह्ययोगः एकोनविंशतितम श्लोकः। तपामि अहम् अहम् वर्षम् निगृह्णामि उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहम्। अर्जुन ओम। गीताचार्य श्री कृष्ण परमात्मा अर्जुन समेतम अस्मान् सर्वान् राजविद्या राजगुह्ययोगं शिक्षयति। परमात्मा वदति, अर्जुन अहम् सूर्यस्य रूपे अग्नि रूपे च सृष्टिम् आवश्यकम् तपः प्रददामि, वर्षम् निगृह्णामि वर्षऋतौ उत्सृजामि च। सृष्टौ ये जीवन्ति तेषां जीवकारणम् अहमस्मि, तथा सर्वेषां मरणस्य कारणमपि अहमस्मि। अर्जुन अहमेव अमृतं मृत्युः च अस्मि। अस्मिन् सृष्टौ यत् किमपि आसीत् अस्ति तथा भविष्यति सर्वेषु अहमेव आसम् अस्मि तथा भविष्यामि। अर्जुन अहमेव सत् असत् च अस्मि। अहं सर्वेषु अन्तर्यामी अस्मि अर्जुन। श्रीमन्नारायणः अन्तर्यामी अस्ति सर्वेषां शरीरेषु सर्वेषु रूपेषु अवस्थासु इच्छासु श्रीमन्नारायणः एव वर्तते इत्यस्य ज्ञानेन सह महात्मानः ज्ञानयज्ञं कुर्वन्ति इति श्रीकृष्णपरमात्मा अत्र वर्णयति। लोकेषु सर्वेषु रूपेषु श्रीमन्नारायणमेव पश्यन्तः स्मरन्तः पूजयन्तः च स्वज्ञानयोगं कर्तुं परमात्मा अस्मान् सर्वान् प्रोत्साहयति। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः ज्ञानयोगं कुर्वन्तः श्रीकृष्णपरमात्मनः शरणं प्राप्तुं प्रयत्नं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। तपामि अहमहं वर्षं निगृह्णामि उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। श्रीमन्नारायण करिष्ये वचनं तव। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः अष्टादशे अध्याये पञ्चषष्टिश्लोकात् सप्ततिश्लोकेषु अष्टविषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् अष्टविषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव, इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा तपः यज्ञः किमपि नास्ति एव।
एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि, मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुग्रहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। तपामि अहम् अहं वर्षं निगृह्णामि उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहम्। अर्जुन ॐ। तपामि अहमहं वर्षं निगृह्णामि उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। श्रीमन्नारायण, करिष्ये वचनं तव। जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्त्वा वयं नारायण अस्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवम् ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 भक्तैः सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 मण्डलं च समापनं भवेत्। प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेषपरिणामः भवति। अतः भवन्तः एवं भवतः कुटुम्बजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये।